आगतम् अत्र भवताम्। पूर्वं भवद्भिः दृष्टं यत् प्राचीनानां मते उपमायाः लक्षणं किं वर्तते। अप्पय्य दीक्षितः प्राचीनलक्षणम् उपन्यस्तवान्, यस्य अर्थः आसीत् उपमानोपमेयत्वयोग्ययोः द्वयोः अर्थयोः हृद्यं साधर्म्यम् उपमा कथ्यते। प्राचीनलक्षणम् एतत् यत् वर्तते तत् चित्रमीमांसाकारेण अप्पय्य दीक्षितेन समालोच्यते। अर्थादत्र दोषः प्रदीयते। एवं प्राचीनलक्षणनिराकरण प्रसंगे एव मम्मटस्यापि यद् उपमायाः लक्षणं वर्तते तदपि निराक्रियते अप्पय्य दीक्षितेन। तत्र भवन्तः पश्यन्तु, अर्थयोः साधर्म्यम् उपमा इति प्रोक्तम्। तत्रोपमालक्षणे द्वयोः इति पदं प्रयुक्तम्। अप्पय्य दीक्षितः कथयति द्वयोः इति विशेषणं किमर्थं वर्तते। किंच द्वित्वसंख्या यदि अपेक्षिता तदा अर्थयोः इत्यत्र द्विवचनं यद् वर्तते तेनैव अर्थगतं द्वित्वं बोधितं भवति। अतः द्वयोः इति कथनं निरर्थकम्। अप्पय्य दीक्षितः लिखति, द्वयोः इति विशेषणं किमर्थं वर्तते, द्वयोः इति विशेषणस्य प्रयोजनं किं वर्तते इति प्रश्नः क्रियते। यदि प्राचीनलक्षणपक्षतः इदम् उत्तरं दीयते यत् द्वयोः इति पदस्य प्रयोजनम् अस्ति अनन्वयालङ्कारे उपमालक्षणस्य गमनं न स्यादिति, अर्थात् उपमालक्षणस्य अतिव्याप्तिः अनन्वयालङ्कारे न स्यात्, यतः तत्र चन्द्रः इव चन्द्रः इत्यत्र एकस्यैव पदार्थस्य साधर्म्यं वर्ण्यते अनन्वयालङ्कारे। तत्र स्वेनैव स्वस्य सादृश्यं वर्ण्यते। अतः अनन्वयालङ्कारे लक्षणस्य अतिव्याप्तिं निवारयितुं द्वयोः इति पदं वर्तते। प्राचीनलक्षणपक्षसाधकम् अप्पय्य दीक्षितस्य वाक्यं वर्तते, स्वस्य स्वेन सादृश्यवर्णनात्मकं स्वस्य स्वेनैव सादृश्यवर्णनात्मकः यः अनन्वयः अलङ्कारः वर्तते तस्य व्युदासार्थम्
तस्य अनन्वयालङ्कारस्य उपमायां संग्राह्यतायाः निराकरणार्थं द्वयोः इति विशेषणं दत्तम्। स्वस्य स्वेन सादृश्यवर्णनात्मकस्य अनन्वयस्य व्युदासार्थं निराकरणार्थम् इति चेत् यदि प्राचीन लक्षणपक्षतः एवं उच्यते यत् उपमायां द्वयोः सादृश्यं वर्ण्यते। अन्वयालङ्कारे एकस्यैव पदार्थस्य सादृश्यं वर्णते, अतः तत्र लक्षणं न गच्छेत्, ततः द्वयोः इति पदं दत्तम्। एवमेव यदि उच्यते तदा अप्पय दीक्षितः कथयति यत् प्रतीपालङ्कारे द्वयोः सादृश्यं वर्ण्यते। प्रतीपालङ्कारे उपमेयम् उपमानी क्रियते, उपमानं च उपमेयी क्रियते, यथा मुखमिव चन्द्रः। तर्हि अत्रापि द्वयोः सादृश्यं वर्णितं भवति। एवमेव उपमेयोपमायाम् अपि वाक्यद्वयेन द्वयोः सादृश्यं वर्णितं भवति। यथा चन्द्र इव मुखं पुनश्च मुखम इव चन्द्रः। पूर्ववाक्ये चन्द्रः उपमानं मुखम उपमेयं वर्तते, परवाक्ये मुखमेव उपमेयम् अस्ति, उपमानं वर्तते, चन्द्रश्च उपमेयः भवति। अत्र उपमेयोपमायां चंद्र प्रतियोगिकं मुख प्रतियोगिकं च सादृश्यं वाक्यद्वये वर्ण्यते। तो अत्रापि द्वयोः सादृश्यम् अस्ति। तर्हि प्राचीनलक्षणस्य अतिव्याप्तिः प्रतीपालङ्कारे भवति, एवं च उपमेयोपमायां भवति। पंक्ति वर्तते एवं अपि। एवं अपि इति कथनस्य तात्पर्यम् अस्ति यत् अनन्वये अतिव्याप्तिं वारयितुं द्वयोः पदं वर्तते। एवं स्वीकारेपि उपमानस्य उपमेयत्व कल्पनात्मके प्रतीपे उपमानस्य उपमेयत्व प्रकल्पनम् आत्मा वर्तते स्वरूपं यस्य तस्मिन् प्रतीपे। एवं च द्वयोः पदार्थयोः पर्यायेण क्रमेण उपमेयत्व कल्पनात्मिकायाम् उपमेयत्वस्य कल्पना वर्तते आत्मा स्वरूपं यस्याः तस्याम् उपमेयोपमायां च अतिव्याप्तिः भवति। अतः द्वयोः इति पदं न देयम्, अतिव्याप्तिः लक्षणस्य भवति। यदि प्राचीन लक्षण पक्षतः एवं उच्यते यत् उपमेयोपमा भवतु अथवा प्रतीपं भवतु,
उभयत्र सादृश्यस्य वर्णनं भवति। वर्णनविषयः सादृश्यं भवति द्वयोः एव पदार्थयोः। अतः प्रतीपम् अपि उपमा एव वर्तते। एवं उपमेयोपमाया अस्ति सापि उपमा एव वर्तते। अतः उपमायाम् एव प्रतीपम् अपि संग्राह्यम् अस्ति। एवं उपमेयोपमापि संग्राह्या वर्तते इति प्राचीनलक्षणपक्षतः कथ्यते। तर्हि अनन्वयालङ्कारः अपि संग्राह्यः भवति। अनन्वयालङ्कारेऽपि एकस्यैव पदार्थस्य सादृश्यं वर्णितं भवति। तर्हि अनन्वयोऽपि उपमायामेव संग्राह्यः स्यात्। यदि प्रतीपस्य संग्रहः क्रियते एवं च उपमेयोपमायाः संग्रहः उपमायामेव यदि क्रियते। पंक्तिः वर्तते तयोः तयोः प्रतीपोपमेयोपमयोः सादृश्यवर्णनसत्वात् सादृश्यवर्णनस्य विद्यमानत्वात् उपमात्वेन संग्राह्यत्वे सति संग्रहणीयत्वे सति तथैव प्रतीपवत् उपमेयोपमावच्च अनन्वयः अपि संग्राह्यः स्यात्। सोऽपि उपमायामेव संग्राह्यः अनन्वयः। अतः द्वयोः इति विशेषणं यत् वर्तते अर्थयोः इत्यस्य तन्न समीचीनम्। एवं अप्पयदीक्षितेन प्राचीनोपमालक्षणे द्वयोः इति यत् पदं वर्तते तस्य खण्डनं कृतं, तस्य प्रयोजनाभावः साधितः। एतस्मिन्नेव प्रसङ्गे अप्पयदीक्षितेन काव्यप्रकाशकारः स्मृतः। अतः तस्य अपि लक्षणं विचार्यते अर्थात् निराक्रियते अप्पयदीक्षितेन। काव्यप्रकाशे लक्षणं वर्तते साधर्म्यम् उपमाभेदे। भेदे सति द्वयोः साधर्म्यं सादृश्यम् उपमा इति काव्यप्रकाशलक्षणस्य अर्थः वर्तते। तत्र मम्मटेन स्वयमेव अस्य सूत्रस्य वृत्तौ लिखितं यत् भेदग्रहणम् अनन्वयव्यभिचाराय वर्तते। अनन्वय व्यवच्छेदाय वर्तते। अनन्वयालङ्कारे उपमाया लक्षणं न गच्छेतिति भेदग्रहणं कृतम्। अप्पयदीक्षितेन लिख्यते एतेन द्वयोहिति पदस्य निराकरणेन साधर्म्यम् उपमाभेदे इति काव्यप्रकाशोक्तलक्षणे काव्यप्रकाशे उक्तं यत् लक्षणं तस्मिन् अनन्वयव्युदाशाय उपमायाम् अनन्वयस्य प्रवेशस्य निषेधाय कृतं यत् भेदग्रहणं तत्प्रत्युक्तं भवति, खण्डितं भवति। अग्रे अप्पयदीक्षितेन उच्यते
प्राचीनाः एवं वक्तुं न शक्नुवन्ति यत् वर्णनविषयं यत्र संभवत् सादृश्यं भवति अबाधितं सादृश्यं भवति तत्रैव उपमा भवति। सादृश्यं भेदघटितं भवति द्वयोः एव भवति अनन्वये तु एकस्यैव तेनैव पदार्थेन स्वस्य स्वेनैव सादृश्यं यत् वर्तते तत् सादृश्यं वस्तुतः संभवत् नास्ति न संभवति। अतः अनन्वये उपमात्वं स्वीकर्तुं न शक्यते। अनन्वयस्य उपमालङ्कारे संग्रहः कर्तुं न शक्यते। किन्तु उपमा तत्रैव भवति यत्र अबाधितं सादृश्यं भवति। अनन्वये तु बाधितं सादृश्यं केवलं स्वद्वितीय व्यवच्छेदं स्वद्वितीयस्य निषेधं ज्ञापयति कि अर्थात एकस्य पदार्थस्य उपमा तेनैव दातुं शक्यते तत्सदृशः कश्चित् अन्यः द्वितीयः पदार्थः नास्ति इति। अप्पै दीक्षितेन लिख्यते न हि संभवत् सादृश्य वर्णने एव उपमात्वम्। अयं नियमः नास्ति यत् संभवत् यत् सादृश्यं तस्य एव वर्णने सति उपमा भवति येन स्वस्य साधर्म्यासंभवात् अनन्वयस्य व्यवच्छेद्यत्वम् और इतरयोः संग्राह्यत्वं च स्यात्। इतरयोः अर्थात प्रतीपस्य उपमेयोपमायाश्च संग्राह्यत्वम् उपमायां स्यात्। एवं मम्मटादिपक्षतः वक्तुं न शक्यते यत् यत्र सादृश्यं बाधितं न भवति तत्रैव उपमा भवति। अतः प्रतीपालङ्कारस्यापि उपमायां संग्रहः भवति एवं उपमेयोपमायाः अपि संग्रहः भवति। एतन्नास्ति यदि उच्यते नहि प्राचीनानां येष सिद्धान्तः वर्तते यत् संभवदेव सादृश्यम् अबाधितम् एव सादृश्यम् उपमा भवति तच्च द्वयोः एव भवति न तु एकस्मिन् इति उच्यते। तर्हि अग्रे लिख्यते तथात्वे हंसीव धवला कीर्तिः स्वर्गंगामवगाहते। अत्र वर्णितं वर्तते कि हे राजन् तव कीर्तिः हंसी इव धवला वर्तते। सा हंसी स्वर्गंगाम् आकाशगंगां मंदाकिनीम् अवगाहते। अत्र वर्णनीयस्य राज्ञः कीर्तौ हंस्याः सादृश्यं वर्णितम्। इदं सादृश्यवर्णनं काल्पनिकमेव वर्तते यतो हि हंस्या कीर्तेः सादृश्यं कविसमये एव प्रसिद्धं वर्तते। संभवत् सादृश्यं नास्ति यतो हि धवलत्वनामकः श्वेतगुणः यः साधारणधर्मः स तु हंस्याम् अस्ति किन्तु कीर्तौ लोके प्रसिद्धः नास्ति। अतः अत्रापि
संभवत सादृश्यस्य वर्णनं वर्तते एवं अत्रापि उपमा नास्ति इति प्राचीनैः वक्तुं न शक्यते। यतो हि अत्र उपमाः सर्वैः स्वीक्रियन्ते एतादृश्यः उपमाः। अप्पय्य दीक्षितेन लिख्यते तथात्वे हंसीव धवला कीर्तिः स्वर्गंगामवगाहते इत्यादौ कल्पित साधर्म्योपमाया। कल्पितं यत् वर्तते साधर्म्यं तद्रूपाया उपमा वर्तते तस्याः उपमायाः अनुपमात्व प्रसंगात् उपमात्वं यत्र न स्यात् संभवत सादृश्य वर्णनमेव उपमा यदि स्वीक्रियते तर्हि हंसीव धवला कीर्ति स्वर्गंगामवगाहते इति सादृश्य वर्णने उपमा लक्षणस्य अव्याप्ति भवति। एतत् उदाहरणम् उपमा न भवति। अतः संभवत सादृश्य वर्णनम् एव उपमा इति स्वीकर्तुं न शक्यते। किंच अग्रे उच्यते यदि प्राचीन पक्षः प्रतिपादयेत् यत् कीर्तौ धवलत्वम् अर्थात् श्वेतगुणः प्रसिद्धः वर्तते। लोके प्रसिद्धः न भवतु नाम किंतु कवि संप्रदाये स प्रसिद्धः अस्ति। अतः अत्र उपमा अस्ति। वयमपि उपमां स्वीकुर्मः। तदा अप्पय्य दीक्षितेन उच्यते दुष्टा उपमा काचन भवति यत्र उपमानोपमेययोः लिंगभेदः भवति। साधारण धर्मगत लिंगभेदः भवति एवं उपमा दोषाः अनेके सन्ति। तर्हि साधर्म्यम् उपमा भेदे इति लक्षणस्य अतिव्याप्तिः दुष्टायामपि उपमायां भवति। तो दुष्टायामपि उपमायां भवति। लिख्यते उपमा लक्षणस्य दुष्टोपमायां अतिव्याप्तिः। पुनश्च उपमा ध्वनिः भवति यः अलंकारः न भवति तत्रापि अस्य लक्षणस्य अतिव्याप्तिः भवति। उपमा लक्षणस्य दुष्टोपमायाम् उपमा ध्वनौ च अतिव्याप्तिः। दुष्टोपमा कुत्र वर्तते? तर्हि अस्ति हंसीव धवलश्चन्द्रः। अत्र हंस्यां स्त्रीत्वं वर्तते एवं चंद्रे पुंस्त्वं वर्तते। धवलः इति पदं यत् वर्तते तेन प्रतिपाद्यः यः श्वेतगुणरूपः धर्मः स चंद्रे अन्वेति, हंस्यां न अन्वेति। हंस्याम् अन्वयार्थं तत्र धवला इति स्त्रीत्वेन परिवर्तनं करणीयं भवति तस्य विशेषणस्य। तर्हि अत्र लिंगभेदात् उपमानोपमेयोः लिंगभेदात् उपमा तु वर्तते किंतु लिंगभेद दुष्टा उपमा वर्तते। अत्रापि प्राचीन लक्षणस्य अतिव्याप्ति भवति। एवमेव सरांसीवामलं नभः। नभः सरांसी इव अमलं वर्तते।
अत्रापि नभः इत्यत्र एकत्व संख्या वर्तते, एक वचनं वर्तते उपमेये। एवं च सरांसि इत्यत्र बहुत्वं बहुवचनं वर्तते। तर्हि अत्र वचनभेदः भवति। अत्र अमलम् इति नपुंसकलिङ्गं यदस्ति तस्य उपमेयेन नभसा एव अन्वयः भवति। पुनः सरोभिः यदा अन्वयः कर्तव्यः तदा धवलानि इति वक्तव्यानि। एवं साधारणधर्मे लिङ्गभेदः कर्तव्यः भवति। तत्र साधारणधर्मे लिङ्गभेदस्य कारणं वर्तते उपमानोपमेयगतः लिङ्गभेदः। अत्र सरसु नपुंसकत्वम् अस्ति, नभसि नपुंसकत्वम् अस्ति। अतः लिङ्गभेदस्तु नास्ति, किन्तु वचनभेदः अत्र वर्तते। सरांसि इति बहुवचनं, नभ इति एकवचनं। तो अत्रापि अतिव्याप्ति स्यात्। अतएव अग्रे लिख्यते किंच सत्यामपि उपमानोपमेयत्व योग्यतायाम्। यद्यपि हंस्याः चन्द्रस्य च उपमानोपमेयत्व योग्यता वर्तते। हंस्याम् उपमानत्वस्य योग्यता अस्ति, चन्द्रे उपमेयत्वस्य योग्यता वर्तते। एवं सरसु उपमानत्वस्य योग्यता वर्तते, नभसि उपमेयत्वस्य योग्यता अस्ति। तो उपमानोपमेयत्वयोः योग्यतायां सत्यामपि एवं सत्यपि हृद्यत्वे अत्र साधर्म्यं यत् वर्तते। हंसि प्रतियोगिकं चंद्रे यत् सादृश्यं वर्णितं, सरः प्रतियोगिकं यत् सादृश्यं नभसि वर्णितं, तत् सादृश्यम् अर्थात् साधर्म्यं हृद्यं वर्तते, आह्लादकं वर्तते। तो एवं अत्र लिंगभेद दुष्टाया उपमा वर्तते। अतः लिंग वचन भेद दुष्टायाम उपमायाम लिंग भेद दुष्टा उपमा वर्तते हंसीव धवलश्चंद्र। वचन भेद दुष्टा उपमा वर्तते सरांसीवा मलम नभः। तो इत्यादि रूपायाम अतिव्याप्ति स्यात्। प्राचीनानाम आलंकारिकाणां यत् पूर्वोक्तम उपमा लक्षणं तस्य अत्र अतिव्याप्तिः भवति। किंच यत्र उपमा प्रधान रूपेण ध्वन्यते तत्र उपमा अलंकार्या भवति, अलंकार रूपा न भवति। किंतु तत्रापि द्वयोः पदार्थयोः उपमानोपमेयत्व योग्ययोः द्वयोः पदार्थयोः हृद्यं सादृश्यं भवति। किंतु तत्सादृश्यम् अलंकार्यं भवति। अलंकारः नास्ति, सौंदर्यस्य साधनं न भवति ध्वन्यमाना उपमा। तत्रापि अतिव्याप्ति भवति। तत्र स्वयमेव अप्पय्य दीक्षितेन उपमा ध्वनेः बहूनि उदाहरणानि अग्रे प्रदर्शितानि। तर्हि एकम् उदाहरणं प्रदर्श्यते। किरति प्रकरं गवां प्रकामं सुमनः स्वच्छतरं निधौ कलानां कतिचित् कलयन्ति यत् प्रबोधं कतिचिन्नेति स तत्स्वभाव एव। अत्र वर्णितं वर्तते यत् कलानां निधि वर्तते चंद्रमा।
तस्मिन् कलानां निधौ चन्द्रमसि स्वच्छतरं धवलतरं स्वच्छतागुणयुक्तं गवां प्रकरम। गो शब्दस्य अर्थः किरणाः, तो किरणानां समूहं सुमनःसु सर्वेषु पुष्पेषु किरति सति क्षिपति सति वर्षति सति कतिचित् एव सुमनांसि पुष्पाणि प्रबोधं कलयन्ति, अर्थात विकसितानि भवन्ति। यदा चन्द्रः स्वकिरणान् सामान्यरूपेण विना भेदभावं सर्वेषु पुष्पेषु विकिरति, तत्र कुमुदं विकसति। कुमुदानि प्रबोधं कलयन्ति, प्रबोधं धारयन्ति, विकसन्ति। कमलं तु कमलानि तु न विकसन्ति। तत्र चन्द्रस्य चन्द्रकिरणानां च न कश्चन दोषः। तत्र स्वभावः एव दुष्टः वर्तते, अर्थात कमलानां स्वभावः वर्तते यत्ते चन्द्रकिरणैः प्रबोधं न प्राप्नुवन्ति, विकसितानि न भवन्ति, किन्तु कुमुदानि एव विकासं प्राप्नुवन्ति। एवं अत्र प्रस्तुतः अर्थः व्यज्यते, प्रस्तुतः अर्थः अत्र प्रतिपादितः वाच्यः वर्तते। नानार्थकः यत्र शब्दः वर्तते गोशब्दः, एवं च प्रकरशब्दः गोशब्दः वर्तते, एवं कलाशब्दः वर्तते। अपरः तद्वशात् व्यञ्जनया अन्यः अर्थः अत्र ज्ञायते, यत् कलानां समासां विद्यानां निधिः कश्चन यः गुरुः भवति, स गवां मने स्ववचनानां प्रयोगं समानरूपेण सुमनःसु सर्वेषु विद्वत्सु अथवा विद्वद्रूपेषु छात्रेषु करोति। कश्चन शास्त्रज्ञः गुरुः समानरूपेण वदति, स्ववचनानां प्रयोगं करोति। तत्र केचन ये प्रतिभानवन्तः भवन्ति, ते तस्य वचनं श्रुत्वा प्रबोधं प्राप्नुवन्ति, तत्तद् विषयस्य ज्ञानं प्राप्नुवन्ति, अपरे न प्राप्नुवन्ति। तत्र गुरोः कश्चन दोषः नास्ति, तद्वचनानामपि कश्चन दोषः नास्ति। स्वभावः एव तत्र प्रतिबन्धकः भवति तेषां, यत् गुरुवचनं श्रुत्वापि न तत्त्वं जानन्ति। कलानां निधौ शास्त्राणाम् आकरे कस्मिंश्चित् गुरौ गवां स्ववचनानाम् अच्छतरं प्रसन्नं विवक्षितार्थ प्रतिपादकं प्रकरं समूहं विकिरति सति वदति सति कतिचिदेव प्रज्ञावन्तः बोधं कलयन्ति, ज्ञानं प्राप्नुवन्ति, अपरे तु न इति स्वभावः एव तेषां वर्तते, यत् केचित् बोधं प्राप्नुवन्ति, केचित् बोधं न प्राप्नुवन्ति। एवं अत्र गो शब्दः तथा च सुमनः शब्दः, अयं शब्दः पुष्पवाचकोऽपि वर्तते एवं विद्वत्वाचकोऽपि वर्तते।
कला शब्दः तत्र चित्रकलादि बोधकः विद्यायाः उपलक्षणं वर्तते। एवं कला चंद्रपक्षे चंद्रस्य अंशाः सन्ति, षोडशांशाः। अत्र उपमालंकारः ध्वन्यते। व्यङ्ग्यः उपमालंकारः अत्र भवति। अर्थात गुरुः यः वर्तते स कलानिधिः चंद्र इव भवति। तस्य वचनं चंद्र किरणवद् भवति। एवं पुष्पसदृशाः भवन्ति सुमनसः विद्वांसः अथवा शिष्याः। एवं अत्र गुरुरूपः यः पदार्थः एवं च चंद्ररूपः यः पदार्थः, तयोः द्वयोः सादृश्यम् अत्र व्यञ्जनावृत्त्या प्रतिपादितं तो सादृश्यवर्णनम् अस्ति। अतः उपमा अलंकार ध्वनौ अपि लक्षणम् अतिव्याप्नोति। अत्र गुरुचंद्ररूपयोः द्वयोः पदार्थयोः उपमानोपमेयत्व योग्यतापि वर्तते। एवं चंद्र सादृश्यम गुरौ यद् वर्ण्यते अथवा गुरु सादृश्यम यत् चंद्रे प्रतिपाद्यते व्यंजनया बोध्यते, तत् हृद्यमपि भवति। एवं प्राचीन लक्षणस्य अतिव्याप्तिः दुष्टोपमायां भवति। एवं च अलंकारध्वनो भवति उपमालंकारध्वनो। ध्वन्यमानः अलंकारः अलंकार्यः भवति, किन्तु ब्राह्मणश्रमणन्यायेन स अलंकार एव उच्यते। अलंकारस्य द्विधा अवस्था भवति। एका वाच्यावस्था। तो वाच्यावस्थायाम् अलंकारः प्रायेण सौंदर्य साधनं भवति, अलंकारः भवति। किन्तु व्यङ्ग्यावस्थायां स एव अलंकरणीयः भवति। तत्र सौंदर्य साधनत्वं न भवति। तथापि वाच्यदशायां यः अलंकार शब्दः प्रयुज्यते स एव व्यङ्ग्यदशायामपि प्रयुज्यते। अतः अलंकारध्वनि इति श्रवणेन भ्रमः न कर्तव्यः। यत् ध्वन्यमानः यः भवति अलंकारः स सौन्दर्यसाधनत्वात् अलंकारः भवति, अपितु अलंकार्यत्वेन भवति ब्राह्मणश्रमणन्यायात्। कश्चित् ब्राह्मणः यदा श्रमणः जातः तर्हि श्रमणावस्थायामपि तं श्रमणान्तरेभ्यः भेदं बोधयितुम् अयं ब्राह्मणः श्रमणः इति प्रयोगः क्रियते। श्रमणावस्थायां ब्राह्मणे ब्राह्मणत्वं नास्ति, पूर्वं ब्राह्मणत्वम् आसीत्, तर्हि पौर्वकालिकं ब्राह्मणत्वम् आदाय तत्र ब्राह्मणशब्देनैव यथा व्यवहारः भवति तथैव उपमायाम् अन्येषु च अलङ्कारेषु वाच्यदशायां यत् अलङ्कारत्वं वर्तते, सौन्दर्यसाधनत्वं वर्तते, तत्र तु अलङ्कारशब्दः मुख्यः वर्तते। किन्तु व्यङ्ग्यदशायां ध्वन्यमानतायां सत्याम् अलङ्कारेषु सौन्दर्यसाधनत्वं न भवति, तथापि अलङ्कारशब्देन उच्यन्ते। अतएव अपैदीक्षितेन उच्यते उदाहरिष्यमाने च उपमाध्वनौ अतिव्याप्तिः। उदाहरिष्यमाणः यः वर्तते उपमाध्वनि तत्र अतिव्याप्तिः भवति। और न हि सोऽप्यलङ्कारः,
अर्थात उपमा ध्वनि यः वर्तते सः अपि अलङ्कारः नास्ति। ब्राह्मण श्रवण न्यायेन ब्राह्मण श्रवणवत् तत्र मने उपमा ध्वनौ अलंकार ध्वनि व्यपदेशः। अलंकार ध्वनि अर्थात अलंकार शब्द युक्त ध्वनि शब्दस्य व्यपदेशः व्यवहारः भवति इति सिद्धान्तात्। एवं अग्रे कथयति अप्पय्य दीक्षितः उपमानोपमेयत्वयोग्ययोः इति विशेषणस्य एवं हृद्यम् इति विशेषणस्य च व्यर्थता वर्तते। स कथयति यदि प्राचीनैः उपमा सामान्यं लक्षयितुम् अभिप्रेतं सा उपमा दुष्टा भवतु अथवा अदुष्टा भवतु, सा उपमा वाच्या भवतु अलंकार रूपा भवतु अथवा ध्वन्यमाना अलंकार्य रूपा भवतु, सर्वासाम् उपमानां सामान्येन लक्षणम् अत्र विधातुम् इष्टम्। अतः कश्चन दोषः नास्ति इति प्राचीनानाम् अभिप्रायः। यदि स्यात् तदा अप्पय्य दीक्षितः कथयति तदा तु उपमानोपमेय अत्वयोग्यत्वयोः इति विशेषणं व्यर्थम्। एवं च दुष्टा उपमा हृद्या न भवति तो अहृद्यापि उपमा यदि संग्राह्या वर्तते भवतः तर्हि हृद्यम् इति साधर्म्य विशेषणं यत् वर्तते तदपि उपमात्वेन भवता हृद्यं यत् साधर्म्य विशेषणं वर्तते तदपि न वाच्यम्। एवं केवलम् एतदेव वक्तव्यम् आसीत् साधर्म्यम् उपमा एतदेव। सा उपमा दुष्टा भवेत् अदुष्टा भवेत् ध्वनिरूपा भवेत् अलङ्काररूपा वा भवेत् इति तु अन्यत्। यतो हि भवतः मते कवि समयस्य कवि सिद्धान्तस्य यत्र प्रसिद्धिः नास्ति तादृशी अपि उपमा यदि दुष्टोपमा संग्राह्या वर्तते भवतः तदा उपमानोपमेयत्वयोः इति विशेषणं हृद्यम् इति च साधर्म्य विशेषणं व्यर्थम्। लिखति अप्पय्य दीक्षितः उपमानोपमेयत्वयोः इति विशेषणस्य एवं हृद्यम् इति विशेषणस्य च व्यर्थता वर्तते। पंक्ति एषा वर्तते यदि च दुष्ट अदुष्ट अलंकार्य अलंकार साधारणोपमा सामान्यम् इति विवक्षितं वर्तते। उपमा सामान्यं दुष्टं भवतु अदुष्टं भवतु अलंकार्यं भवतु अलंकारः वा भवतु। अतः साधारणम् उपमा सामान्य लक्षणम् एव कर्तुम् अभीष्टं वर्तते। तदा अतिव्याप्तिस्तु न भवति, न उक्ता अतिव्याप्तिः इति वक्तुं शक्यते, किन्तु तदा उपमानोपमेयत्वयोग्यत्वयोः इति हृद्यमिति च व्यर्थम्। कवि समय प्रसिद्ध्यभावादि दुष्टोपमायाः अपि संग्राह्यत्वात् कवेः यः समयः वर्तते सिद्धान्तः वर्तते तत्र या प्रसिद्धिः वर्तते तस्याः प्रसिद्धेः अभावेन अभावादिना या दुष्टोपमा अलङ्कारः वर्तते सोऽपि यदि संग्राह्यः वर्तते तर्हि विशेषणद्वयमेतं न वाच्यम्। एवं अप्पय्य दीक्षितेन प्राचीनः यः वर्तते प्राचीनं यत् वर्तते उपमायाः प्रतिपादकं लक्षणं तन्निराकृतम्।
सारं वर्तते अत्र उपमानोपमेयत्वयोः इति पदं न वाच्यम् एवं च द्वयोः इति पदं न वाच्यम् एवं च साधर्म्यम् इत्यस्य हृद्यं यदि विशेषणं दीयते तदपि न वाच्यं भवति यदि भवतां मते एतत् उपमा सामान्य लक्षणं स्वीक्रियते तदा। अन्यथा तो उपमा विशेष लक्षणं यदि स्वीक्रियते, निर्दुष्टोपमा लक्षणं स्वीक्रियते, अलंकार भूतोपमा लक्षणं स्वीक्रियते, तदा तु दोषः भवत्येव। एवं अपैदीक्षितेन उपमा लक्षणं यत् प्राचीनानाम् आसीत् तन्निराकृतम्।